ॐ दिव्यभवनसंस्थिताय नमः ॐ मणिमण्डपसंसिद्धशेषशयनसेविताय नमः ॐ दिव्यसुन्दरविग्रहाय नमः ॐ समन्विताय नमः ॐ क्षीरसागरमध्यस्थ श्वेतद्वीपदिवासकाय नमः ॐ विरजानदीतीरस्थ वैकुण्ठपुराधीश्वराय नमः कमलावनसञ्चराय नमः ॐ विरजासरित्तरङ्गक्रीडासक्तमनोहराय नमः ॐ निजभक्त नित्यसूरिदीयहृदयविहारिणे नमः ॐ अनन्तगरुडभक्तिसेवाकैङ्कर्यतोषिताय नमः ॐ श्रवणासक्तमानसाय नमः ॐ नारद तुम्बुरवीणानादब्रह्मसमर्चिताय नमः ना ॐ नारदमुनिसुमधुरसुमनोहर महती सङ्गीतनादोद्भूत ब्रह्मानन्दरसपोषागाराय नमः ॐ सनकसनन्दसनत्कुमारसनत्सुजातमुनिमानस नित्यनिरन्तरसञ्चारजनितानन्दस्वरूपाय नमः ॐ अक्रोरोर्धवादिभक्तचित्तप्रगाढचिन्तनकुङ्कुमपरिरञ्जित पादपद्मयुगलाय नमः ॐ शुकशौनकसूतजैमिनी ऋषिपरम्परामूलबीजोत्पत्तिहेतवे नमः ॐ अनेकमहर्षिकृतप्रगाढतपःसमाधिसञ्जनितदिव्यज्ञाननिधये नमः ॐ वेदवेदान्तपुराणेतिहासागम शास्त्रमूलरहस्यतत्त्वपदार्थाय नमः ॐ सङ्गीतसाहित्यनाट्यशिल्पचित्रलेखनादिकलाकारणदेवताहृदयक्षेत्रस्थाय नमः ॐ पञ्चभूतगर्भितनित्यनिरन्तरप्रसारप्रवाहानन्त चैतन्यमूर्तये नमः ॐ सर्वजीव सर्वजीवनाविधमनोभावोद्भवस्थितिलयप्रवर्तकाय नमः ॐ सर्वविधाश्रित शरणागतानन्यविनिर्मला व्याजनिजभक्तशीघ्रोद्धरणतः पराय नमः ॐ श्रवणकुन्दलकान्तिप्रतिबिम्बितवदनाय नमः ॐ दुर्लभविशिष्टमानवजन्म परमार्थ सिद्धि साधक भक्ति मार्गैक गम्यय नमः